श्री मालारोहण जी। ओंकार वेदांति शुद्धात्मतत्त्वं प्रणमामि नित्यं तत्त्वार्थसाधम्। ज्ञानमयं सम्यक् दर्शने त्वं सम्यक् चरणं चैतन्यरूपम्। नमामि भक्तं श्रीवीरनाथं नन्दं चतुष्टं त्वं विक्तरूपम्। मालागुणं बोधन्ति त्वं प्रबोधं नमामिहं केवलीनन्दसेतम्। कायाप्रमाणं त्वं ब्रह्मरूपं निरञ्जनं चेतनलक्ष्यने त्वम्। भावे अनेकत्वं जे ज्ञानरूपं ते शुद्धदेष्टि सम्यक् बीजम्। संसारदुःखं ये नरविरक्तं ते समयच्युतं जिन उक्तदेष्टम्। मिथ्यात्मयमोहरागादिखण्डं ते शुद्धदेष्टि तत्त्वार्थसार्थम्। शल्यं प्रियं चित्तनिरोधने त्वं जिन उक्तवाणी हृदयचेतयत्वम्। मिथ्यात्देवं गुरुधर्मदूरं शुद्धं स्वरूपं तत्त्वार्थसार्थम्। जे मुक्तिसुखं नरकोऽपि सार्थं सम्यक् शुद्धं ते नरधरे त्वम्। रागादयो पुण्यपापाय दूरं ममात्मा स्वभावं ध्रुवशुद्धदेष्टम्। श्रीकेवलं ज्ञानविलोकितत्वं शुद्धं प्रकाशं शुद्धात्मतत्त्वम्। सम्यक् ज्ञानं चरनन्तसौख्यं तत्त्वार्थसार्थं त्वं दर्शने त्वम्। सम्यक् शुद्धं हृदयं ममस्तं तस्य गुणमाला गुप्तस्य बीजम्।
सप्ततत्त्वं षट्दर्भजोक्तं पदार्थकाया गुणचेतने त्वम् विश्वं प्रकाशं तत्त्वानि वेदं श्रुतं देवदेवं शुद्धात्मतत्त्वम् देवं गुरं शास्त्रगुणानि नेत्वं सिद्धं गुणं तोलः कारणेत्वम् धर्मं गुणं दर्शनज्ञानचरणं मालाय गुत्थतं गुणतत्त्वरूपम् पडिमाय ज्ञारा तत्त्वानि पेखं व्रतानि शीलं तपदानचेत्त्वम् सम्यक् शुद्धं ज्ञानं चरित्रं सदर्शनं शुद्धमलमविमुक्तम् मूलं गुणं पालन्ति ये विशुद्धं शुद्धं मयं निर्मलधारये त्वम् ज्ञानं मयं शुद्धधरन्ति चेत्तं ते शुद्धदेष्टि शुद्धात्मतत्त्वम् संकाय दोषं मदमानमुक्तं मूढं त्रयं मिथ्या मायानादिष्टम् अनाय षट्कर्म मलपञ्चवीतं तिक्तस्य ज्ञानी मलकर्ममुक्तम् शुद्धं प्रकाशं शुद्धात्मतत्त्वं समतसङ्कल्प विकल्पमुक्तम् रत्नत्रयं लङ्कृतविश्वरूपं तत्त्वार्थसार्थं बहुभक्तियुक्तम् जे धर्मलीना गुणचेतने त्वं ते दुःखहीना जिनशुद्धदृष्टि सम्प्रोषितत्वं सोज्ञानरूपं प्रजन्ति मोक्षं छिन्नमेकत्वम् जे शुद्धदेष्टि सम्यक् शुद्धं मालागुणं कण्ठहृदयविरुलितम् तत्त्वार्थसार्थं च करोति नित्वं संसारमुक्तं शिवसख्यबीजम्
राजं वनवासले त्वं किं तव तवेत्वं बहुभिः अनन्तम् श्रीवीरनाथम् उक्तन्ति शुद्धं सुनु श्रीराया माला गुणार्थम् किं रत्न किम् अर्थ किं राजनार्थं किं तव तवेत्वं न विमाल्यतेष्टम् किं रत्नकार्यं बहुभिः अनन्तं किम् अर्थं न हि कोऽपि कार्यम् किं राजचक्रं किं कामरूपं किं तव तवेत्वं विनचोत्तदेष्टि जे इन्द्रधरणेन्द्र गन्धर्वचक्षं नानाप्रकारं बहुभिः अनन्तम् तेनन्तं प्रकारं बहुभेयकृत्वं मालानादेष्टं कथितं जिनेन्द्रम् जे शुद्धदेष्टि सम्यक्तजोक्तं जिन उक्त सत्यं सुतत्त्वार्थसाधम् आशा भयलोभ अस्नेहसिक्तं ते मालदेष्टं हृदयकण्ठरुलितम् जिनस्य उक्तं जे शुद्धदेष्टि सम्यक्तधारी बहुगुणसमेद्धम् ते मालदिष्टं हृदयकण्ठरुलितं मुक्तिप्रवेशं कथितं जिनेन्द्रम् सम्यक्तशुद्धं मिथ्याविरक्तं लाजं भयं गारवजेभिषिक्तम् ते मालदिष्टं हृदयकण्ठरुलितं मुक्तस्य गामि जिनदेव कथितम् जे दर्शनं ज्ञानचारित्रशुद्धं मिथ्यातरागादि असत्यं च सिक्तम् ते मालदिष्टं हृदयकण्ठरुलितं सम्यक्तशुद्धं कर्मं विमुक्तम् पदस्थपिण्डस्थरूपस्थचेतं रूपातीतं जे ध्यानयुक्तम् आरतिरौद्रं मयमानसिक्तं ते मालदिष्टं हृदयकण्ठरुलितम्
शुद्धं जिन उक्त साधं मिथ्यात्रिभेदं मलरागखण्डं ते मालदिष्टं हृदयकण्ठरुलितम् जे चेतना लक्षणोचेतनित्वम् अचेतं विनाशि असत्यं च तिक्तम् जिन उक्त सार्थं सुतत्वं प्रकाशं ते मालदिष्टं हृदयकण्ठरुलितम् जे शुद्धबुद्धस्य गुणसत्स्वरूपं रागादिदोषं मलपुञ्जतिक्तम् धर्मं प्रकाशं मुक्तिप्रवेशं ते मालदिष्टं हृदयकण्ठरुलितम् जे सिद्धनन्तं मुक्तिप्रवेशं शुद्धं स्वरूपं गुणमालग्रहीतम् जे के विभव्यात्मसम्यक् शुद्धं ते जानति मोक्षं कथितं जिनेन्द्रम् इति श्री मालारोहण जी।